सूर्याय सहस्रभानवे नमोऽस्तु वैश्वानरजातवेदसे त्वमेव चार्घ्यं प्रतिगृह्णदेव देवाधिदेवाय नमो नमस्ते। नमो भगवते तुभ्यं नमस्ते जातवेदसे। दत्तमर्घ्यं मया भानो त्वं गृहाणो नमस्ते। एहि सूर्य सहस्रांशो तेजो राशि जगत्पते अनुलम्बायं भगत्या गृहाणार्घ्यो नमस्तुते, गृहाणार्घ्यो नमस्तुते। सर्वदेवाधिदेवाय सर्वरोगविनाशिने आयुरारोग्यमैश्वर्यं देहि देवो नमस्तुते। ॐ ह्रीं फं सः विरञ्च नारायणाय प्रकाश शक्ति सहिताय मार्तण्ड भैरवाय इदमुदे अर्घ्याणि समर्पयामि। नमो।